संस्कृतस्ते गंगा प्रवहति देवोपि संस्कृतं कथयति। पञ्चविंशः सर्गः। श्रीरामेणानुयुक्तेन विश्वामित्रेण ताटकायाः जन्म विवाह शापादि प्रसंगं श्रावयित्वा तस्य ताटकावधाय प्रेरणम्। अथ तस्याप्रमेयस्य मुनेर्वचनमुत्तमम् श्रुत्वा पुरुषशार्दूलः प्रत्युवाच शुभां गिरम्। अल्पवीर्या यदा यक्षी श्रूयते मुनिपुङ्गव कथन्नागसहस्रस्य धारयत्यबलाबलम्। इत्युक्तं वचनं श्रुत्वा राघवस्यामितौजसः हर्षयन् लक्ष्मणया वाचा सलक्ष्मणमरिन्दमम्। विश्वामित्रो ब्रवीद्वाक्यं शृणुयेन बलोत्कटा वरदानकृतं वीर्यं धारयत्यबलाबलम्। पूर्वमासीन्महायक्षः सुकेतुर्नाम वीर्यवान् अनपत्यः शुभाचारः स च तेऽपि महत्तपः। पितामहस्तु सुप्रीतस्तस्य यक्षपतेस्तदा कन्या रत्नं ददौ राम ताटकां नाम नामतः। ददौ नागसहस्रस्य बलञ्चास्याः पितामहः नत्वेव पुत्रं यक्षाय ददौ चासौ महायशाः। तां तु बालां विवर्धन्तीं रूपयौवनशालिनीं जम्भपुत्राय सुन्दाय ददौ भार्यां यशस्विनीं। कस्यचित्त्वथ कालस्य यक्षी पुत्रं व्यजायत मारीचन्नाम दुर्धर्षं यः शापाद्राक्षसो भवत्। सुन्दे तु निहते राम अगस्त्यं ऋषिसत्तमं ताटका सह पुत्रेण प्रदर्शयितुमिच्छति। भक्षार्थं जातसंरम्भा गर्जन्ती साभ्यधावत आपतन्तीं तु तान् दृष्ट्वा अगस्त्यो भगवान् ऋषिः राक्षसस्त्वं भजस्वेति मारीचं व्याजहारसः। अगस्त्यः परमामर्षः ताटकामपि शप्तवान् पुरुषादि महायक्षी विकृता विकृता नना इदं रूपं विहायाशु दारुणं रूपमस्तु ते। सैषा शापकृतामर्षा ताटका क्रोधमूर्छिता देशमुत्सादयत्येनम् अगस्त्याचरितं शुभम्। एनां राघव दुर्वृत्तां यक्षीं परमदारुणां गोब्राह्मणहितार्थाय जहि दुष्टपराक्रमाम्। नहि येनां शापसंसृष्टां कश्चिदुत्सहते पुमान् निहन्तुं त्रिषु लोकेषु त्वामृते रघुनन्दन। नहि ते स्त्रीवधकृते घृणाकार्या नरोत्तम चातुर्वर्ण्यहितार्थं हि कर्तव्यं राजसूनुना। नृशंसमनुशंसं वा प्रजारक्षणकारणात्
पातकं वा सदोषं वा कर्तव्यं रक्षता सदा। राज्यभार नियुक्तानां एष धर्मः सनातनः। अधर्म्यां जहि काकुत्स्थ धर्मो ह्यस्यान्न विद्यते। श्रूयते हि पुरा शक्रो विरोचन सुतान्रप पृथिवीं हन्तुमिच्छन्तीं मन्थरामभ्यसूदयत। विष्णुना च पुरा राम भृगुपत्नी पतिव्रता अनिन्द्रं लोकमिच्छन्ति काव्यमाता निषोदिता। एतैश्चान्यैश्च बहुभिः राजपुत्रैर्महात्मभिः अधर्मसहिता नार्यो हता पुरुषसत्तमैः। तस्मादेनां घृणां त्यक्त्वा जहिमच्छासनान्रप। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चविंशः सर्गः। नमः संस्कृताय।